बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैशागुं हेडयीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्जां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुष्ट्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यं धनुः कपर्दिनो